श्री संकटनाशन गणेशस्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यमायुष्कामार्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थे लभते विद्यां धनार्थे लभते धनम् पुत्रार्थे लभते पुत्रान् मोक्षार्थे लभते गतिम्। जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीनारदपुराणे संकष्टनाशनं नाम गणेशस्तोत्रम्। हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वतीश मुखपङ्कज पद्मबन्धो श्रीशादिदेव गणपूजित पादपद्मा वल्लीसनाथ मम देहि करावलम्बम्। देवादिदेवनुत देवगणाधिनाथ देवेन्द्रवन्द्य मृदुपङ्कज मञ्जुपाद देवर्षि नारद मुनीन्द्र सुगीत कीर्ते वल्लीसनाथ मम देहि करावलम्बम्। नित्यान्नदान निरताखिल रोगहारिम् तस्मात् प्रदान परिपूरित भक्तकामा श्रुत्यागम प्रणववाच्य निजस्वरूपा वल्लीसनाथ मम देहि करावलम्बम्। क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूल पाशादिशस्त्र परिमण्डित दिव्यपाणि श्रीकुण्डलीश धृततुण्ड शिखीन्द्रवाह वल्लीसनाथ मम देहि करावलम्बम्। देवादिदेव रथमण्डल मध्यवेद्य देवेन्द्रपीठ नगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमाना वल्लीसनाथ मम देहि करावलम्बम्। हारादिरत्नमणियुक्त किरीटहार केयूरकुण्डल लसत्कवचाभिराम हे वीरतारक जयामर बृन्दवन्द्या वल्लीसनाथ मम देहि करावलम्बम्। पञ्चाक्षरादिमनुमन्त्रित गाङ्गतोयै पञ्चामृतैः प्रमुदितेन्द्र मुखैर्मुनीन्द्रैः पट्टाभिषिक्त हरियुक्त परासनाथ वल्लीसनाथ मम देहि करावलम्बम्। श्रीकार्तिकेय करुणामृत पूर्ण दृष्ट्या कामादिरोग कलुषीकृत दुष्टचित्तम् भक्त्वा तु मामव कलाधर कान्ति कान्त्या वल्लीसनाथ मम देहि
करावलम्बम् सुब्रह्मण्य करावलम्बम् पुण्यं ये पठन्ति द्विजोत्तमः ते सर्वे मुक्तिमयान्ति सुब्रह्मण्य प्रसादतः सुब्रह्मण्य करावलम्बमिदं प्रातरुत्थाय यः पठे कोटिजन्म कृतं पापं तत्क्षणादेव नश्यति ऋणविमोचन महागणपतिस्तोत्रम् स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति ऋणविमोचन महागणपतिस्तोत्रम् विमलपटी कमलकुटी पुस्तकरुद्राक्षसस्तहस्तपुटी कामाक्षी पक्ष्मलाक्षी कलितविपञ्ची विभासी वैरिञ्ची शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदाम् जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां च दधतीं पद्मासने संस्थिताम् वन्दे त्वां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता
या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पंचमं जगति ख्याता षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्ता अष्टमं ब्रह्मचारिणी नवमं बुद्धिधात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादश नामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती। शारदा शारदाम्भोज वदना वदनाम्भुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात् कटाक्षे दयार्द्रां करे ज्ञानमुद्रां कलाभिर्विनिद्रां कलापैः सुभद्रां पुरस्त्रीं विनिद्रां पुरस्तुङ्गभद्रां भजे शारदाम्बामाजस्रं मदम्बां शरद्योत्स्नाशुद्धां शशियुतजटाजूट मकुटा वरत्रासत्राण स्फटिकघटिका पुस्तककरा सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमा धूरिणाः फणितयः उच्छिष्टगणपतिस्तोत्रम् देव्योवाच नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरमण्डितवक्त्रं
पूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रोणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रीयुगलेन युक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भावाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रम् शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तुकामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननतरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं स भीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेशौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्या वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्ष्या
सम्भोगलोलं मदविह्वलाङ्गम् विघ्नौघविध्वंसनसक्तमेकम् नमामि कान्तं विरदाननं तम् हेरम्ब उद्यत्र विकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनांश्च सर्वान् स पातु रथ्यासु सदा गजास्यः द्वैपायनोक्तानि स निश्चयेन स्वदन्तकोट्यानिखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौली स्तपोभिरुग्रं मनसा स्मरामि क्रीडातटां ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातम् विश्वेश्वरं वाग्भिरभीष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यम् पदं त्रिलोक्यामददत्सुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरयानितान्तम् दारिद्र्यसङ्घं स विदारयेन्नः इति श्रीरुद्रयामलतन्त्रे हरगौरी संवादे उच्छिष्टगणेशस्तोत्रं समाप्तम्। श्रीसुब्रह्मण्यभुजङ्गम् सदा बालरूपापि वेघ्नात्रिहन्त्री महादन्तिवक्त्रापि पञ्चास्यमान्य विधीन्द्रादिमृग्या गणेशाभिधामे विधत्ता श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यम् चिदेका षडास्या हृदे द्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चेत्तगेहम् महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा सन्निधानं गतामानवामि भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धे स्तरङ्गालयं यान्ति तुङ्ग तथैवापदः सन्निधौ सेवतां मे इति वोर्मि पङ्क्ति नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहन्तम् गिरौ मन्निवासे नरायेधिरूढ सदा पर्वते राजते तेधिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढ सदेवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनि
हरन्तं श्रयामो गुहं तं लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसंच्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणद्धं सखे मञ्जुलेत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमाना पणत्किङ्किणीमेखला शोभमाना लसद्धेमपट्टेन वेद्योतमाना कटिं भावये स्कन्दते दीप्यमाना पुलिन्देशकन्याघना भोगतुङ्ग स्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोर स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृताण्ड निरस्ते भशुण्डान् विशत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणशौण्ड सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदा षण्मृगाङ्कायदि स्युः समुद्यन्त एव स्थिताश्चेत् समन्तात् सदा पूर्णबिम्बाकळङ्कैश्च हीना सदा त्वन्मुखाना ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्च कटाक्षावलीभृङ्गसङ्घोज्ज्वलानि सुधास्यन्दिबिम्बाधराणि ससूनु तवालोकये षण्मुखाम्भोरुहाणि विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्दिशो द्वादशस्वीक्षणेषु मयीषत्कटाक्षसकृत्पातितश्चे भवेत्ते दयाशीलका नामहानिः सुताङ्गोद्भवो मेऽसि जीवेति षट्धा जपन्मन्त्रमीशो मुदा जेघ्रतेयान् जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिराम चलत्कुण्डलश्रीलसत्कण्डभागः कटौ पीतवासाकरे चारुशक्ति पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेति हस्त्रान् प्रसार्य वयत्यादराच्छङ्करे मातुरं कात् समुत्पत्यतातं श्रयन्तं कुमारं हराश्लेष्टगात्रं भजे बालमूर्तिम् कुमारे ससूनो गुहस्कन्दसेनापते शक्तिपाणे मयूराधिरूढ पुलिन्दान् पजाकान्तभक्तातिहारिन् प्रभो तारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रियेणष्टसन्ध्ये विचेष्टे कफोत्कारिवक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं त्रुतं मे दयालो भवाग्रे गुहत्वम् कृतान्तस्य दूतेषु चण्डेषु कोपादहच्छेन्धिभिन्धेति मां तर्जयत्सु
मयूरं समारोह्यमाभैरिति त्वं पुरशक्तिपाणेर्ममायाहि शीघ्रम् प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम् न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया शूरनाम हतस्तारकसिंहवक्त्रस्य दैत्यः ममान्तःहृदि स्थं मनक्लेशमेकं नाहंसि प्रभो किं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे भवद्भक्तिरोधं सदा क्लप्तबाधं ममाधिं द्रुतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठक्षयास प्रमेह ज्वरोन्मादगुल्मादिरोगा महान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात्तारकारे द्रवन्ते दृशिस्कन्दमूर्ते श्रुतौ स्कन्दकीर्तेर्मुखे मे पवित्रं सदा तच्चरित्रम् करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलीना ममाशेषभावा मुनीनामुताहो नृणां भक्तिभाजमभीष्टप्रदा सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वर्थदाने गुहादेवमन्यं न जाने न जाने कलत्रं सुता बन्धुवर्गपशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्त स्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार मृगा पक्षिणोदं शकाये च दुष्टा तथा व्याधयो बाधकाये मदङ्गे भवच्चक्तितीक्ष्णाग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चातिबालो भवान् लोकतात क्षमस्वापराधं समस्तं महेश नमः केकिनेशक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमं जयापारधामं जयामोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदाने ससूनो भुजङ्गाख्यवृत्तेन क्लप्तं स्तवं य पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायु लभेत् स्कन्दसायोच्यमन्ते नरः सः इति श्रीपरमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतकृतौ श्रीसुब्रह्मण्यभुजङ्गम्
सरस्वती कवचम्। ॐ ह्रीं सरस्वत्यै स्वाहा शिरो मे पातु सर्वतः। श्रीं वाग्देवतायै स्वाहा भालं मे सर्वदावतु। ॐ सरस्वत्यै स्वाहेति श्रोत्रं पातु निरन्तरम्। ॐ श्रीं ह्रीं भारत्यै स्वाहा नेत्रयुग्मं सदावतु। ॐ ह्रीं वाग्वादिन्यै स्वाहा नासां मे सर्वतोऽवतु। ह्रीं विद्याधिष्ठातृदेव्यै स्वाहा श्रोत्रं सदावतु। ॐ श्रीं ह्रीं ब्राह्म्यै स्वाहेति दन्तपङ्क्तिः सदावतु। ऐमित्येकाक्षरो मन्त्रो मम कण्ठं सदावतु। ॐ श्रीं ह्रीं पातु मे ग्रीवां स्कन्धं मे श्रीं सदावतु। श्रीं विद्याधिष्ठातृदेव्यै स्वाहा वक्षः सदावतु। ॐ ह्रीं विद्यास्वरूपायै स्वाहा मे पातु नाभिकाम्। ॐ ह्रीं क्लीं वाण्यै स्वाहेति मम पृष्ठं सदावतु। ॐ सर्ववर्णात्मिकायै पादयुग्मं सदावतु। ॐ वागधिष्ठातृदेव्यै सर्वाङ्गं मे सदावतु। ॐ सर्वकण्ठवासिन्यै स्वाहा प्राच्यां सदावतु। ॐ ह्रीं जिह्वाग्रवासिन्यै स्वाहाग्निदिशि रक्षतु। ॐ ऐं ह्रीं श्रीं सरस्वत्यै बुधजनन्यै स्वाहा। सततं मन्त्रराजोऽयं दक्षिणे मां सदावतु। ॐ ह्रीं श्रीं त्र्यक्षरो मन्त्रो नैऋत्यां मे सदावतु। कविजिह्वाग्रवासिन्यै स्वाहा मां वारुणेवतु। ॐ सदम्बिकायै स्वाहा वायव्ये मां सदावतु। ॐ गद्यपद्यवासिन्यै स्वाहा मामुत्तरेवतु। ॐ सर्वशास्त्रवासिन्यै स्वाहैशान्यां सदावतु। ॐ ह्रीं सर्वपूजितायै स्वाहा चोत्वं सदावतु। ऐं ह्रीं पुस्तकवासिन्यै स्वाहा धूमां सदावतु। ॐ ग्रन्थबीजरूपायै स्वाहा मां सर्वतोऽवतु। इति ते कथितं विप्र सर्वमन्त्रौघविग्रहम्। इदं विश्वजयं नाम कवचं ब्रह्मरूपकम्। पुरा श्रुतं धर्मवक्त्रात् पर्वते गन्धमादने। तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित्। गुरुमभ्यच्य विधिवद्वस्त्रालङ्कारचन्दनैः प्रणम्य दण्डवद्भूमौ कवचं धारयेत् सुधीः। 5 जपेनैव सिद्धं तु कवचं भवेत्। यदि स्यात् सिद्धकवचो बृहस्पतिसमो भवेत्। महावाग्मी कवीन्द्रश्च त्रैलोक्यविजयी भवेत्। शक्नोति सर्वं जेतुं स कवचस्य प्रभावतः। इदं ते कान्वशाखोक्तं कथितं कवचं मुने। स्तोत्रं पूजाविधानं च ध्यानं वैवन्दनं तथा। इति श्रीब्रह्मवैवर्ते महापुराणे प्रकृतिखण्डे नारद-नारायण-संवादे चतुर्थोऽध्याये श्रीसरस्वती कवचम्। रणक्षुद्रघण्टानिनादाभिरामम् चलत्ताण्डवोद्दण्डवत्पद्मतालम् लसत्तुन्दिलाङ्गोपरिव्यालहारम् गणाधीशमीशानसूनुं तमीडे ध्वनिध्वंसवीणालयोल्लासिवक्त्रम्
पुरच्छुण्डदण्डोल्लसद्बीजपूरम् गलद्धर्पसौगन्ध्यलोलालिमालम् गणाधीशमीशानसूनुं तमीडे प्रकाशज्जपारक्तरत्नप्रसूना प्रवालप्रभातारुणज्योतिरेकम् प्रलम्बोदरं वक्रतुण्डैकदन्तम् गणाधीशमीशानसूनुं तमीडे विचित्रास्फुरद्रत्नमालाकिरीटम् किरीटोल्लसच्चन्द्ररेखाविभूषम् विभूषैकभूषं भवध्वं सहेतुम् गणाधीशमीशानसूनुं तमीडे भुदं चद्भुजावल्लरीदृश्यमूलो उच्चलद्भ्रूलताविभ्रमभ्राजदक्षम् मरुत्सुन्दरी चामरैः सेव्यमानम् गणाधीशमीशानसूनुं तमीडे स्फुरन्निष्ठुरालोलपिङ्गाक्षितारम् कृपाकोमलोदारलीलावतारम् कलाबिन्दुगं गीयते योगिवर्त्यै गणाधीशमीशानसूनुं तमीडे यमेकाक्षरं निर्मलं निर्विकल्पं गुणातीतमानन्दमाकारशून्यम् परं पारमोङ्कारमाम्नाय गर्भं वदन्ति प्रगल्भं पुराणं तमीडे चिदानन्दसान्द्राय शान्ताय तुभ्यं नमो विश्वकर्ते च हर्ते च तुभ्यं नमोऽनन्तलीलाय कैवल्यभासे नमो विश्वबीज प्रसीदेस्य सूनो इमं सुस्तवं प्रातरुत्थाय भक्त्या पठेद्यस्तु मर्त्यो लभेत् सर्वकामान् गणेशप्रसादेन सिद्ध्यन्ति वाचो गणेशे विभो दुर्लभं किं प्रसन्ने इति श्रीमत्शङ्कराचार्यकृत श्रीगणेशभुजङ्गम् श्रीगणेशभुजङ्गम् गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीदाय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्
इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम् सुमुखाय सुसुण्डाग्रात् क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्धविलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु मङ्गलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टापापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनने मङ्गलं विघ्नराजाय विघहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये इति श्रीगणेश मङ्गलाष्टकम् सम्पूर्णम्।